ओम श्री सीतारामचंद्राभ्यां नमः। अथ त्रयोविंशः सर्गः। इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिशि च ततः सर्वा राक्षसे निर्जगामः। निष्क्रान्ते राक्षसेन्द्रेतु पुनरन्तः पुरं गते राक्षस्यो भीमरूपास्ता सीतां समभिदुद्रुवुः। ततः सीतामुपागम्य राक्षस्य क्रोधमूर्छिता परं परुषया वाचा वैदेहीमिदमब्रुवन्। पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीते न बहुमन्यसे। ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधतां राक्षसी सीतां करतलोदरीं। प्रजापतीनां सन्नाम तु चतुर्थोऽयं प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्येति विश्रुतः। पुलस्तस्य तु तेजस्वी महर्षिर्मानसः सुतः नाम्ना स विश्रवा नाम प्रजापतिशमप्रभः। तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। मयोक्तं चारु सर्वांगी वाक्यं किं नानुमन्यसे। ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत् विवृत्य नयने कोपान् मार्जार सदृशे क्षणा। येन देवास्त्रयस्त्रिंशत् देवराजस्य निर्जितः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हति। वीर्योत्सिक्तस्य शूरस्य संग्रामे स्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लिप्ससे। प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैष्यति रावणः। समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं तदुत्सृज्य त्वामुपैष्यति रावणः। अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत् अस्कृद्भीमवीर्येण नागा गन्धर्वदानवा निर्जिताः समरेजेन स्वते पार्श्वमुपागतः। तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमर्थं राक्षसेन्द्रस्य भार्या त्वं नेच्छसे धमे। ततस्तां दुर्मुखी नाम राक्षसी वाक्यमब्रवीत् यस्य सूर्यो न तपति भीतो यस्य समारुतः न वाति स्माय तापांगी किं त्वं तस्य न तिष्ठसे। पुष्पवृष्टिं च तरवो मुमुचुर्जस्य वैभयात् शैलाः शुश्रुवुः पानीयं जलदाश्च यदिच्छति। तस्य नैऋतराजस्य राजराजस्य भामनी किं त्वं न कुरुषे बुद्धिं भार्यार्थे रावणस्य हि। साधुते तत्त्वतो देवी कथितं साधु भामिनी गृहान् सुस्मिते वाक्यमन्यथा न भविष्यसि। इत्यार्थ श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे त्रयोविंशः सर्गः। ओम श्री सीतारामचंद्रार्पणमस्तु। अथ चतुर्विंशः सर्गः। ततः सीतां समस्तास्ता राक्षस्यो विद्यतानना परशुं परुषा नरः मूचुस्तद्वाक्यमप्रियं। किं त्वमन्तःपुरे सीते सर्वभूतमनोरमे महार्हसैनोपेते न वासमनुमन्यसे। मानुषी मानुषस्यैव भार्या त्वं बहुमन्यसे। प्रत्याहारमनुमराम नैवं जाति भविष्यति। त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारमुपसंगम्य विहरस्व यथा सुखम्। मानुषी मानुषं तं तु राममिच्छसि शोभने राज्यात् भ्रष्टमसिद्धार्थं विक्लवन्तमनिन्दिते। राक्षसीनां वचः श्रुत्वा सीता पद्मनिभेक्षणा नेत्राभ्याम् अश्रुपूर्णाभ्यां इदं वचनमब्रवीत्। यदिदं लोकविद्विष्टा मुदाहरत संगता नैतन्मनसि वाक्यं मे किल विषं प्रतितिष्ठति। न मानुषी राक्षसस्य भार्या भवितुमर्हति। कामं खादात्मां सर्वा न करिष्यामि गोवचः। दीनो वा राज्यहीनो वा जो मे भर्ता स मे गुरु। तम नित्यमनुरक्तास्मि यथा सूर्यं सुवर्चला। यथा शची महाभागा शक्रं समुपतिष्ठति। अरुन्धति वसिष्ठं च रोहिणी शशिनं यथा। लोपामुद्रा यथा अगस्त्यं सुकन्या च वनं यथा। सावित्री सत्यवन्तं च कपिलं श्रीमती यथा। सौदासं मदयन्ती व केसनी सगरं यथा। नैषधं दमयन्ती व भैमी पतिमनुव्रता। तथाहम् इक्ष्वाकुवरं रामं पतिमनुव्रता। सीताया वचनं श्रुत्वा राक्षसः क्रोधमूर्छितः भर्त्सयन्ति स्म परुषैर्वाक्ये रावणचोदिताः। आवलीन स निर्वाक्यो हनुमान सिंहपाद्रुमे सीतां संतर्जयन्ति सा राक्षसी रसृणोत्कपिः। ताम् अभिक्रम्य संरब्धा वेपमानां समन्ततः भृशं संलिलिहुर्दीप्तान् प्रलम्बान् दशनच्छदान्। ऊचुश्च परमक्रुद्धा प्रगृह्यासु परस्वधान्। नेयमर्हति भर्तारं रावणं राक्षसादिकं सावर्ष्यमाना भीमाभिराक्षसेभिर्वराङ्गना। सा बाष्पमपमार्जन्ति सिंसपां तामुपागमत्। ततस्तां सिंसपां सीता राक्षसीभिः समावृता। अभिगम्य विशालाक्षी तस्थो शोकपरिप्लुता। तां कृशां दीनवदनां मलिनाम्बरवासिनीं भर्त्सयान् चक्रीडे भीमा राक्षस्यस्ता समं ततः। ततस्तु विनता नाम राक्षसी भीमदर्शना। अब्रवीत् कुपिताकारा कराला निर्णतोदरी। शीते पर्याप्तमेतावत् भर्तुस्नेहः प्रदर्शितः। सर्वत्रातिकृतं भद्रे व्यसनायोपकल्पते। परितुष्टास्मि भद्रं ते मानुषस्ते कृतो विधिः। ममापि तु वचः पथ्यं ब्रुवन्त्याः कुरु मैथिली। रावणं भज भर्तारं सर्वरक्षसां। विक्रान्तमापतन्तं च सुरेशमिव वासवम्।
दक्षिणं त्यागशीलं च सर्वस्य प्रियवादिनं मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रय दिव्यांगरागा वैदेही दिव्याभरणभूषिता अद्य प्रभृति लोकानां सर्वेषाम् ईश्वरी भव अग्ने स्वाहा यथा देवी सचिवेन्द्रस्य शोभने किं ते रामेण वैदेही कृपणेन गतायुषा एतदुक्तं च मे वाक्यं यदि त्वं न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वं भक्षिष्यामहे वयम् अन्या तो विकटा नाम लम्बमान पयोधरा अब्रवीत् कुपिता शीतां मुष्टिमुद्यम्य तर्जति बहुन्य प्रतिरूपाणि वचनानि सुदुर्मते अनुक्रोशान् मृदुत्वाच्च सोढानि तव मैथिली न च नः पुरुषे वाक्यं हितं काल पुरस्कृतम् आनीतास्मि समुद्रस्य पारमन्ये दुरासदं रावणन्तः पुरे घोड़े प्रविष्टा चासि मैथिली रावणस्य गृहे रुद्धा अस्माभिस्त्वभिरक्षिता न त्वं शक्तः परित्रातुमपि साक्षात् पुरन्दरः कुरुष्व हितवादिन्या वचनं मम मैथिली अलमश्रुनिपातेन त्यज शोकमनर्थकं भज प्रीतिं प्रहर्षं च त्यजन्ति नित्यदैन्यतां सीते राक्षसराजेन परिक्रीड यथा सुखं जानीमहे यथा भीरु स्त्रीणां यौवनमध्रुवं यावन्नते व्यतिक्रामेत् तावत् सुखमवाप्नुहि उद्यानानि च रम्यानि पर्वतोपवनानि च सह राक्षसराजेन वरत्वं चरत्वं मदिरेक्षणे स्त्री सहस्राणि ते देवी वसे स्थास्यन्ति सुन्दरी रावणं भज भर्तारं भर्तारं सर्वरक्षसाम् उत्पाट्य वाते हृदयं भक्षिष्यामि मैथिली यदि मे व्याहृतं वाक्यं न यथावत् करिष्यसि ततश्चण्डोदरी नाम राक्षसी क्रूरदर्शना भ्रामयन्ती महत्स्थूलमिदं वचनमब्रवीत् इमां हरिणसावाक्षीं त्रासोत्कम्पपयोधरां रावणेन हृतां दृष्ट्वा दौडहृदो मे महानयम् यकृत्क्लेहं महत्क्रोडं हृदयं च सबन्धनं गात्राण्यपि तथा शीर्षं खादेयमिति मे मतिः ततस्तु प्रवत्सा नाम राक्षसी वाक्यमब्रवीत् कण्ठमस्या निशंसाया पीडयामः किमास्यते निवेद्यतां ततो राज्ञे मानुषी सा मृतेतिह नात्र कश्चन सन्देहः खादतेति सवक्षति ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीत् विशस्येमां ततः सर्वान् समान् कुरुतपिण्डकान् विभजाम ततः सर्वा विषादो मे न रोचते पेयमानीयतां क्षिप्रं माल्यं च विविधं बहु ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत् अजामुख्या यदुक्तं वै तदेव मम रोचते सुराचानीयतां क्षिप्रं सर्वशोकविनाशिनी मानुषं मांसमास्वाद्य नित्यामोथ निकुम्भिलाम् एवं निर्भस्यमाना सा सीतासुरसुतोपमा राक्षसेभिर्विरूपाभिर्धैर्यमुत्सृज्य रोदिति इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे चतुर्विंशः सर्गा। ओं श्री सीतारामचन्द्रार्पणमस्तु। अथ पंचविंशः सर्गः। अथ तासां वदन्तीनां परुषं दारुणं बहु राक्षसीनां सौम्यानां रुडोदजनकात्मजा एव मुक्ता तु वैदेही राक्षसीभिर्मनस्विनी उवाच परमत्रस्ता बाष्पगद्गदया गिरा न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं खादत मां सर्वा न करिष्यामि वो वचः सा राक्षसी मध्यगता सीतासुरसुतोपमा न शर्मलेभे शोकार्ता रावणेनेव भर्त्सिता वेपते स्माधिकं सीता विसन्ति वाङ्गमात्मनः वने यूथ परिभ्रष्टा मृगी कोकैरिवार्दिता सात्वशोकस्य विपुलां शाखामालम्ब्य पुष्पितां चिन्तयामास शोकेन भर्तारं भग्नमानसा सा स्नापयन्ति विपुलोस्तनो नेत्रजलस्रवै चिन्तयन्ति न शोकस्य तदान्तमधिगच्छति सा वेपमाना पतिता प्रभाते कदली यथा राक्षसीनां भयत्रस्ता विवर्णवदना भवत् तस्या सा दीर्घबहुला वेपन्त्या सीतया तदा ददृशे कम्पिता वेणी व्यालीव परिसर्पति सा निःश्वसन्ति शोकार्ता कोपोपहत चेतना आर्ता व्यसृजदश्रूणि मैथिली बिलल्लापः च हारामेति च दुःखार्ता हा पुनर्लक्ष्मणेति च हा स्वस्त्रुर्मम कौसल्ये हा सुमित्रेति भामनि लोकप्रवादः सत्योऽयं पंडितैः समुदाहृता अकाले दुर्लभो मृत्युः स्त्रिया वा पुरुषस्य वा यत्राहमाभिक्रूडाभिः राक्षसीभिरिहार्दिता जीवामि हीना रामेण मुहूर्तमपि दुःखिता एषाल्पपुण्या कृपणा विनशिष्याम्यनाथवत् समुद्रमध्ये नौपूर्णा वायुवेगैरिवाहता भर्तारं तमपश्यन्ति राक्षसी वशमागता सीदामि खलु शोकेन कूलं तोयहतं यथा तं पद्मदलपत्राक्षं सिंहविक्रान्तगामिनं धन्याः पश्यन्ति मे नाथं कृतज्ञं ते अवादिनं सर्वथा तेन हीनाया रामेण विदितात्मना तीक्ष्णं विषयमिवास्वाद्य दुर्लभं मम जीवनं कीदृशं तु महापापं मया देहान्तरे कृतं तेनेदं प्राप्यते घोरं महादुःखं सुदारुणं जीवितं त्यक्तुमिच्छामि शोकेन मातावृता राक्षसीभिश्च रक्षन्त्या रामो नासाद्यते मया धिगस्तु खलु मानुष्यं धिगस्तु परवश्यतां न शक्यं यत् परित्यक्तुमात्मच्छन्देन जीवितम् इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे पंचविंशः सर्गा। ओं श्री सीतारामचन्द्रार्पणमस्तु।
प्रसक्ताश्रो अथ षड्विंशः सर्गः प्रसक्ताश्रोमुखी एवं ब्रुवती जनकात्मजा अधोगतमुखी बाला विलप्तुमुपचक्रमे उन्मत्तेव प्रमत्तेव भ्रान्तित्येव शोचति उपावृत्ता किशोरी व विचेष्टन्ति महीतले राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा रावणेन प्रमथ्याः मानीता क्रोशति बलात् राक्षसी वसमापन्ना भर्त्स्यमाना च दारुणं चिन्तयन्ति सुदुःखार्ता नाहं जीवितुमुत्सहे नहि मे जीवितेनार्थो नैवार्थेन च भूषणे वसन्त्या राक्षसी मध्ये विना रामं महारथम् अस्मसारमिदं नूनमथमाप्यजरामरं हृदयं मम जेनेदं न दुःखेन विशीर्यते धिग्मामनार्जमसतिं याहं तेन विना कृता मुहूर्तमपि जीवामि जीवितं पापजीविका चरणेनापि सव्येन न स्पृशेयं निशाचरं रावणं किं पुनरहं काम्येयं विगर्हितं प्रत्याख्यानं न जानाति नात्मानं नात्मनः कुलं यो निसंसत्स्वभावेन मां प्रार्थितुमिच्छति छिन्ना भिन्ना प्रभिन्ना वा दीप्ता वाग्नो प्रदीपिता रावणं नोपतिष्ठेयं किं प्रलापेन वश्चिरं ख्यातः प्राज्ञः कृतज्ञश्च सानुक्रोशश्च राघवः सद्वृत्तो निरनुक्रोशः संके मदभाग्यसंक्षयात् राक्षसानां जनस्थाने सहस्राणि चतुर्दश एकेनैव निरस्तानि स मां किं नाभिपद्यते निरुद्धा रावणेनाहमल्पवीर्येण रक्षसा समर्थः खलु मे भर्ता रावणं हन्तुमाहवे विराधो दण्डकारण्ये येन राक्षसपुङ्गवा रणे रामेण नीतः स मां किं नाभिपद्यते कामं मध्ये समुद्रस्य लङ्केयं दुष्प्रदर्शना न तु राघवबाणानां गतिरोधो भविष्यति किं नु तत्कारणं येन रामो दृढपराक्रमः रक्षसा प्रहृतां भारजामिष्टं जो नाभिपद्यते यः स्थां मां न जानीते संके लक्ष्मण पूर्वजः जानन्नपि समित तेजस्वी धर्षणां मर्शयिष्यति हेतेति मां जोधिगत्य राघवाय निवेदयेत् गृध्रराजोऽपि शरणे रावणेन निपातितः कृतं कर्म महत्येन मां तथाभ्यवपद्यता निष्ठता रावणवधे वृद्धेनापि जटायुषा यदि मामिह जानीयात् वर्तमानां हि राघवः अद्य बाणैरभिक्रुद्धः कुर्जाल्लोकमराक्षसं निर्दहेत् च पुरीं लङ्कां निर्दहेत् च महोदधिं रावणस्य च नीचस्य कीर्तिं नाम च नाशयेत् ततो निहतनाथानां राक्षसीनां गृहे गृहे यथाहमेवं रुद्धि तथा भूयो न संशयः अन्विष्य रक्षसां लङ्कां कुर्जाद्रामः स लक्ष्मणः नहि ताभ्यां रिपुर्दृष्टो मुहूर्तमपि जीवति चिता धूमा कुलपथा गृध्रमण्डलमण्डिता अचिरेणैव कालेन श्मशानसदृशी भवेत् अचिरेणैव कालेन प्राप्स्याम्येन मनोरथं दुष्प्रस्थानोऽयमाभाति सर्वेषां वो विपर्ययः जादृशानि तु दृश्यन्ते लङ्कायाम् अशुभानि तु अचिरेणैव कालेन भविष्यति हतप्रभा नूनं लङ्का हते पापे रावणे राक्षसाधिपे सोऽसमेष्यति दुर्धर्षा प्रमदा विधवा यथा पुण्योत्सव समृद्धा च नष्टभर्त्री स राक्षसा भविष्यति पुरी लङ्का नष्टभर्त्री तथाङ्गना नूनं राक्षसकन्यानां रुदतीनां गृहे गृहे श्रोष्यामि न चिरादेव दुःखार्तानां इह ध्वनिं सान्धकाराः हतद्योता हतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निर्दग्धा रामसायकै यदि नाम ससूरो मां रामो रक्तान्तलोचनः जानीयात् वर्तमानां यां राक्षसस्य निवेशने अनेन तु निशंसेन रावणेनाधमेन मे संयोजस्तु निर्दिष्टस्तस्य कालोऽयमागतः स च मे निभीतो मृत्युरस्मिन् दुष्टेन वर्तते अकार्यं येन जानन्ति नेदिताः पापकारिणः अधर्मात् तु महोत्पातो भविष्यति हि साम्प्रतं नैते धर्मं विजानन्ति राक्षसा पिशितासना ध्रुवं मां प्रातरासार्थं राक्षसः कल्पयिष्यति साहं कथं करिष्यामि तं विना प्रियदर्शनं रामं रक्तान्तनयनमपश्यन्ति सुदुःखिता क्षिप्रं वैवस्वतं देवं पश्येयं पतिना विना न जाना जीवतिं रामः स मां भरतपूर्वजः जानन्तो तु न कुर्यातां नौर्व्यां हि परिमार्गणं नूनं ममैव शोकेन स वीरो लक्ष्मणाग्रजः देवलोकमितो यातस्त्यक्त्वा देहं महीतले धन्या देवाः सगन्धर्वा सिद्धाः स परमर्षयः मम पश्यन्ति ये वीरं रामं राजीवलोचनम् अथवा नहि तस्यार्थो धर्मकामस्य धीमता मया रामस्य राजर्षिर्भार्यया परमात्मनः दृश्यमाने भवेत् प्रीतिः सौहृदं नास्ति अदृश्यता नाशयन्ति कृतघ्नास्तु न रामो नाशयिष्यति किं वा मध्ये गुणः केचित् किं वा भाग्यक्षयो हि मे या हि सीतावरार्हेण हीना रामेण भामनी श्रेयो मे जीवितान्मर्तुं विहीनाया महात्मना रामादकृश्चारित्रात् शूरात् शत्रुनिबर्हनात् अथवा न्यस्तशस्त्रौ तो वने मूलफलासनो घातरो हि नरश्रेष्ठो चरन्तो वनगोचरो अथवा राक्षसेन्द्रेण रावणेन दुरात्मना छद्मना घातितो शूरो भ्रातरो रामलक्ष्मणो साहमेवं विधे काले मर्तुमिच्छामि सर्वतः न च मे भीतो मृत्युरस्मिन् दुःखेति वर्तति
धन्या खलु महात्मानो मुनिः सत्यसम्मता जितात्मानो महाभागा येषां नस्ता प्रिया प्रिये प्रियान्न संभवेत् दुःखम् अप्रियादधिकं भवेत् ताभ्यां हिते वियुज्यन्ते नमस्तेषां महात्मनां साहं त्यक्ता प्रियेणेव रामेण विदितात्मना प्राणस्त्यक्षामि पापस्य रावणस्य गतावसम्। इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे षड्विंशः सर्गः। ओम श्री सीतारामचन्द्रार्पणम् अस्तु। ओम जलक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद पुरुषोत्तमा।